अथ श्रीकृष्णाष्टकम्। पालयाच्युतपालयाजितपालया कमलालया लीलया धृतभूधराम्बुरुहोदर स्वजनोदर मध्वमानसपद्मभानुसमं स्मर प्रतिमं स्मर स्निग्धनिर्मलशीतकान्तिलसन्मुखं करुणोन्मुखम् हृद्यकम्बुसमानकन्धरमक्षयं दुरितक्षयं स्निग्धसंस्तुतरूप्यपीठकृतालयं हरिमालयं पालयाच्युता। अङ्गदादिसुशोभिपाणियुगेन संशुभितैनसं तुङ्गमाल्यमणीन्द्रहारसरोरसं खलनीरसं मङ्गलप्रदमन्थदामविराजितं भजताजितं तङ्गृणे वररूप्यपीठकृतालयं हरिमालयं पालयाच्युता। पीनरम्यतनूदरं भज हे मनः शुभ हे मनः स्वानुभावनिदर्शनाय दिशन्तमर्थिसुशन्तमम् आनतोऽस्मि निजार्जुनप्रियसाधकं खलबाधकं हीनतोज्झितरूप्यपीठकृतालयं हरिमालयं पालयाच्युता। हैमकिङ्किणिमालिकारशनाञ्चितं तमवञ्चितं कम्रकाञ्चनवस्त्रचित्रकटिङ्घनप्रभयाघनम् नम्रनागकरोपमोरुमनामयं शुभधीमयं नौम्यहं वररूप्यपीठकृतालयं हरिमालयं पालयाच्युता। वृत्तजानुमनोज्ञजङ्घममोहदं परमोहदं रत्नकल्पनखत्विषाहृतहृत्तमस्ततिमुत्तमम् प्रत्यहं रचिताचनं रमया स्वया गतया स्वयं चित्तचिन्तय रूप्यपीठकृतालयं हरिमालयं पालयाच्युता। चारुपादसरोजयुग्मरुचामरोच्चय चामरोदारमूर्धज भारमण्डलरञ्जकं कलिभञ्जकम् वीरतोचितभूषणं वरनूपुरं स्वतनूपुरं धारयात्मनि रूप्यपीठकृतालयं हरिमालयं पालयाच्युता। शुष्कवादिमनोतिदूरतरागमोत्सवदागमं सत्कवीन्द्रवचो विलासमहोदयं महितोदयम् लक्षयामि यतीश्वरैः कृतपूजनं गुणभाजनं धिक्कृतोपमरूप्यपीठकृतालयं हरिमालयं पालयाच्युता। नारदप्रियमाविशाम्बुरुहेक्षणं निजरक्षणं तारकोपमचारुदीपयतान्तरे गतचिन्तरे धीरमानसपूर्णचन्द्रसमानमच्युतमानमा द्वारकोपमरूप्यपीठकृतालयं हरिमालयं पालयाच्युता। रूप्यपीठकृतालयस्य हरेः प्रियं दुरिताप्रियं तत्पदार्चकवादिराजयतीरितं गुणपूरितम् गोप्यमष्टकमेतदुच्छमुदे ममास्त्विह निर्मम प्राप्य शुद्धफलाय तत्र सुकोमलं हृतधीमलं। पालयाच्युता। इति श्रीभाविसमीरवादिराजतीर्थश्रीचरणविरचितं श्रीकृष्णाष्टकम्।